राधे राधे कुंज बिहारी श्री हरिदास। श्रीमद् भगवत गीता मूल पाठ तृतीय अध्याय। श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समाधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यावश्यः कर्म सर्वप्रकृतिजैर्गुणैः। कर्मे इन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्तविन्द्रियाणि मनसा नियम्य रभते अर्जुन कर्मे इन्द्रियैः कर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायोऽध्याकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थकर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञाः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रस्विष्यध्वमेषवोऽसित्वष्टकामधुक् देवान् भवयातानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयःपमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषः भुञ्जते ते त्वङ्घपापा ये पचन्त्यात्मकारणात्। आनन्दभवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भव। कर्म बृहोद्भवं वृद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारामो मोघां पार्थ स जीविति। य सत्त्वामृतिरेव स्या
दातं तृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर आसक्तोऽध्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिः मा स्थिता जनकायतः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरित् श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते नामे पार्थस्थितकर्तव्यं तिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदिहायं न वर्तेयं जातु कर्मण्यतन्त्रितः मम वर्तमानो वर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका न कार्यं कर्म चेदहं शङ्करस्य च कर्ता स्यामपुहान्यामिमाः प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जन्ये दज्ञानं कर्मसङ्गिना जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्सन् विदो मन्दान् कृत्सन् विना विचालयेत् मयि सर्वाणि कर्माणि सन्नस्याध्यानात्मचेतसा निराशीरनिर्ममो भूत्वा युद्धयस्व विगतज्वरः ये मे मत्मिदं नित्यं मनोतिष्ठन्ति मानवाः श्रद्धावान्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढा सन्तान् वृद्धिनाष्ट न चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवापनी प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्यैनेन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ त्योरनावस्मगच्छेत् तौ हास्य परिपन्थिनौ श्रेयान् सर्वधर्मो विगुणः परधर्मात् स्वनुष्ठतात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः
श्रीभगवानुवाच कामयैष क्रोधैष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनामिहि वैरिणम् धूमेनाविर्यते बहिर्यथादर्शो मलेन च यथोलब्धेनावृतो गर्भस्तथा तेनेदमावृतम् आवृत्तं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोर्बुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियमय भरतर्षभ पापमानं प्रजहिध्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संसद्ध्यात्मात्मना जाहि शत्रुं महाबहो कामरूपं दुरासदम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। राधे राधे।